ीलकण्डमहादेवती जय नागेन्द्रहारा य त्रिलोचनाय भसमाङ्गरागाय महेश्वराय नित्याय शोदाय दिगम्बराय तस्मै नकारा य नमः शिवाय मन्दाकिनी चन्दन लिलचन्दनचर्चिताय नन्दीश्वर प्रथमो नाथ महेश्वराय बहु पुष्प सुबोधिताय तस्मै मकारा य नमः शिवाय शिवाय गौरी वदनाव्यवृन्दा सूर्याय दक्षा ध्वरणाशकाय श्रीनीलकण्ठाय प्रसादध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार मुनीन्द्रदेवाचितशिखराय चन्दार्गवैश्वा नरलोचनाय तस्मै वकारा य नमः शिवाय य च स्वरूपा यजटादराय पिनाकहस्ता यसनातनाय दिव्याय देवा यदिगम्बराय तस्मै यकारा य नमः शिवाय तस्मै यकारा य नमः शिवाय